श्रीभगवानुवाच हन्त ते कथयिष्यामि दिव्याह्यात्मविभूतयः प्राधान्यतः कुरु श्रेष्ठ नास्यन्तो विसरस्य मे आदित्यानामहं विष्णो ज्योतिषं रविरं सुमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसाम् वसूनां पावकश्चास्मि मेरुशिखरिणामहम् महर्षीणां भृगुरहं गिरामस्मेघमक्षरम् यज्ञानां ज्ञानयज्ञोऽस्मि सावराणां हिमालयः सर्ववृक्षाणां देवर्षीणां सदानवः गन्धर्वाणां चित्ररथानां कपिलो मुनिः उच्चैः सर्वसमस्वानां विद्यमाम्